सर्वेभ्यः नमो नमः। सुप्रभातञ्च। अथ भारतीये नाट्यशास्त्रे जातिविकल्पं नाम 28तम अध्यायस्य तृतीयभागं शृणुमः। द्वैग्रामिकीनां जातीनां सर्वासामपि नित्यशः अंशास्त्रिषष्टिर्विज्ञेयास्तेषां चैवांशवद्ग्रहः। अंशग्रहविधिम् इदानीं वक्ष्यामः। मध्यमोदीच्यवायास्तु नन्दयन्त्यास्तथैव च तथा गान्धारपञ्चम्याः पञ्चमोऽंशो ग्रहस्तथा दैवत्याश्च तथा ह्यंशौ विज्ञेयो दैवतर्षभौ पञ्चम्याश्च तथा ज्ञेयौ ग्रहांशौ पञ्चमर्षभौ। गान्धारोदीच्यवायास्तु ग्रहांशौ षड्ज मध्यमौ आर्षभ्याश्च ग्रहा अंशा दैवतर्षभसप्तमा। गान्धारश्च निषादश्च ह्यार्षभश्च तथा परः निषादिन्यास्त्रयो ह्येते ग्रहा अंशाश्च कीर्तिताः। षड्ज पञ्चमगान्धारैस्त्रिभिरेव प्रकीर्तिता अंशैर्ग्रहैस्तथा चैव विज्ञेया षड्ज कैशिकी षड्जश्च मध्यमश्चैव निषादो दैवतस्तथा षड्जोदीच्यवती जातेर्ग्रहा अंशाश्च कीर्तिताः। पञ्चमश्चार्षभश्चैव निषादो दैवतस्तथा कार्मारव्या बुधैरंशा ग्रहाश्च परिकीर्तिताः। गान्धारश्चार्षभश्चैव पञ्चमोऽथ निषादवान् चत्वारोंशा भवन्त्यान्ध्र्या ग्रहाश्चैव तथैव हि षड्जश्चाधर्षभश्चैव मध्यमः पञ्चमस्तथा मध्यमायाग्रसाज्ञेया अंशाज्ञैव सथैवताः। निषादषड्ज गान्धारमध्यमः पञ्चमस्तथा गान्धारी रक्तगान्धार्योर्ग्रहा अंशाः प्रकीर्तिताः। शाब्जी दैवतगान्धार षड्जमध्यमपञ्चमैः ग्रहैरंशैश्च विज्ञेया विकृता स्वरयोगतः। कैशिक्याश्चार्षभं हित्वा ग्रहांशा षट्स्वरा स्मृताः सप्तस्वरग्रहांशा तु विज्ञेया षड्जमध्यमा। एते त्रिषष्टिर्विज्ञेया सर्वास्वंशास्तु जातिषु अंशवश्च ग्रहास्तासां सर्वासामेव नित्यशः। सर्वासामेव जातीनां त्रिजातिस्तु गणस्मृतः ते च सप्तगणाज्ञेया वर्धमानस्वरा बुधैः। एकस्वरो द्विस्वरश्च त्रिस्वरोऽधश्चतुस्वरः पञ्चस्वरः चतुर्धा स्यात् एकधा सप्त षट्स्वरौ। एतदुक्तं मया त्वासां ग्रहांश परिकल्पनं पुनश्चैव प्रवक्ष्यामि न्यासापन्यासयोगतः। पञ्चांशात्तु भवेत् षाड्जी निषादर्षभ वर्जिता अपन्यासो भवेदत्र गान्धारः पञ्चमस्तथा न्यासश्चात्र भवेत् षड्जो लोप्यः सप्तम एव च। षड्ज गान्धारसञ्जारः षड्ज दैवतयोस्तथा षाढवं सप्तमापेतं मल्पौ वै सप्तमर्षभौ
गान्धारस्य च बाहुल्यं तत्र कार्यं प्रयोक्तृभिः आर्षभ्यां वृषभस्त्वंशो निषादो धैवतस्तथा एत एव ह्यपन्यासा न्यासश्चापृषभस्मृतः षट्पञ्चस्वरता चात्र षड्ज पञ्चमयोर्विना धैवत्यां धैवतो न्यासस्त्वंशा वृषभधैवतौ अपन्यासा भवन्त्यत्र धैवतर्षभमध्यमाः षड्ज पञ्चमहीनं तु पाञ्चस्वत्यं विधीयते पञ्चमेन विना चैव षाडवं परिकीर्तितम् आरोहिणौ च तौ कार्यौ लङ्घनीयौ तथैव च निषादश्चर्षभश्चैव गान्धारो बलवांस्तथा निषादिन्या निषादोंशो स गान्धारर्षभस्तथा एत एव ह्यपन्यासा न्यासश्चैवात्र सप्तमः धैवत्या इव कर्तव्ये षाडवौडविते तथा तद्वच्च लङ्घनीयौ तु बलवन्तस्तथैव च अंशास्तु षड्ज कैशिक्याः षड्ज गान्धारपञ्चमाः अपन्यासा भवन्त्यत्र षड्ज पञ्चमसप्तमाः गान्धारश्च भवेन्यासो हैनस्वर्यं न चात्र तु दौर्बल्यं चात्र कर्तव्यं मध्यमस्यर्षभस्य च षड्जश्च मध्यमश्चैव निषादो धैवतस्तथा स्युः षड्जोदीच्यवांशास्तु न्यासश्चैव तु मध्यमः अपन्यासो भवत्यस्य धैवतश्षड्ज एव च परस्परांशगमनम् इष्टदश्च विधीयते षाट्स्वर्यं वृषभापेतं कार्यं गान्धर्ववेदिभिः पञ्चमर्षभहीनं तु पाञ्चस्वर्यं तु तत्र वै षड्जश्चाप्युषभश्चैव गान्धारश्च बली भवेत् गान्धारस्य च बाहुल्यं मन्द्रस्थाने विधीयते सर्वोंशा षड्जमध्यायामपन्यासास्तथैव च षड्जश्च मध्यमश्चापि न्यासौ कार्यौ प्रयोक्तृभिः गान्धार सप्तमापेतं पाञ्चस्वर्यं विधीयते षाडवं सप्तमापेतं कार्यं चात्र प्रयोगतः सर्वस्वराणां सञ्जार इष्टतस्तु विधीयते षड्जग्रामाश्रिता ह्येता विज्ञेया सप्तजातयः अतः परं प्रवक्ष्यामि मध्यमग्रामसंश्रयाः गान्धार्याः पञ्च एवांशा धैवतर्षभवर्जिता षड्जश्च पञ्चमश्चैव ह्यपन्यासो प्रकीर्तितौ गान्धारश्च भवेन्यासः षाडवं चर्षभं विना धैवतर्षभयोर्हीनं तथा चौढवितं भवेत् लङ्घनीयौ च तौ नित्यम्
आर्षभात् दैवतं व्रजेत् विहितस्त्विति गान्धार्या स्वरन्यासांशगोचर लक्षणं रक्तगान्धार्या गान्धार्या एव यत्स्मृतं दैवतो बलवानत्र दौर्बल्यं तस्य लोपतः गान्धारषड्जयोश्चात्र सञ्जारश्चार्षभाद्विना अपन्यासस्तथा चैव मध्यमस्तु विधीयते गान्धारोदीच्य वांशौ तु विज्ञेयौ षड्ज मध्यमौ पाञ्चस्वत्यं भवेन्नात्र शाश्वत्यं वृषभं विना कार्यश्चान्दरमार्गश्च न्यासोपन्यास एव च षड्जोदीच्यवती वत्तु स तु सर्वविधिस्मृतः मध्यमाया भवन्त्यंशा विना गान्धारसप्तमौ एद एव ह्यपन्यासा न्यासश्चैव हि माध्यमः मध्यमः गान्धारसप्तमापेदं पाञ्चस्वर्यं विधीयते षाडवं चाप्यगान्धारं कर्तव्यं तु प्रयोगतः षड्जमध्यमयोश्चात्र कार्यं बाहुल्यमेव हि गान्धारलङ्घनं चात्र कार्यं नित्यं प्रयोक्तृभिः मध्यमोदीच्य वा पूर्णाह्यंश एकस्तु पञ्चमः शेषो विधिस्तु कर्तव्यो गान्धारोदीच्युवाङ्गतः द्वावंशावथ पञ्चम्यां ऋषभः पञ्चमस्तथा सनिषादावपन्यासौ न्यासश्चैव तु पञ्चमः मध्यमावत्तु कर्तव्ये षाडवौडविते तथा दौर्बल्यं चात्र कर्तव्यं षड्जगान्धारमध्यमैः कुर्यादप्यत्र सञ्चारं पञ्चमस्यर्षभस्य च गान्धारम् अगमनं चाल्पम् सप्तमात् सम्प्रयोजयेत् अथ गान्धारपञ्चम्याः पञ्चमोंशः प्रकीर्तितः ऋषभः पञ्चमश्चैव ह्यपन्यासौ प्रकीर्तितौ न्यासश्चैव तु गान्धारः सा च पूर्णस्वरा सदा पञ्चम्यायश्च गान्धार्या सञ्जारः स विधीयते पञ्चमश्चर्षभश्चैव गान्धारोऽधनिषादवान् चत्वारोंशा भवन्त्येष चत्वारोंशा भवन्त्यान्त्र्यामपन्यासास्त एव हि गान्धारर्षभयोश्चापि सञ्चारस्तु परस्परं सप्तमस्य च षष्ठस्य न्यासो गत्यनुपूर्वशः षड्जस्य लङ्घनं चात्र
नास्ति चौडवितं सदा नन्दयन्त्यां क्रमन्यासापन्यासांशाः प्रकीर्तिताः गान्धारो मध्यमश्चैव पञ्चमश्चैव नित्यशः षड्जोलोप्यश्च लङ्घ्यश्च नान्ध्री सञ्चरणं भवेत् लङ्घनं वृषभस्यापि तच्च मन्द्रगतं स्मृतं तारगत्या तु षड्जस्तु कदाचिन्नादिवर्तते गान्धारो वाग्रहः कार्यस्तथा न्यासश्च नित्यशः कार्मारव्यास्मृताह्यंशा ऋषभः पञ्चमस्तथा धैवतश्च निषादश्चाप्यपन्यासास्त एव तु पञ्चमश्च भवेन्यासु हैनस्वर्यं न चात्र तु गान्धारस्य विशेषेण सर्वतो गमनं भवेत् कैशिक्यास्तु तथा ह्यंशाः सर्वे चैवर्षभं विना एत एव ह्यपन्यासा न्यासौ गान्धारसप्तमौ धैवतींश निषादे च न्यासः पञ्चम इष्यते अपन्यासः कदाचित्तु ऋषभोऽपि विधीयते आर्षभे षाडवं चात्र धैवतर्षभवर्जितं तथा चौडवितं कुर्यात् बलिनौ चान्त्यपञ्चमौ दौर्बल्यं वृषभस्यात्र लङ्घनं च विशेषतः अंशवत्कल्पितश्चान्ये षाडवे तु विधीयते षड्जमध्यावदत्रापि सञ्जारस्तु भवेदिह एवमेता बुधे ज्ञेया जातयो दशलक्षणाः यथा यस्मिन् रसेयाश्च गततो मे निबोधत। इति भारतीये नाट्यशास्त्रे जातिविकल्पनं नाम 28तम अध्यायः समाप्तः। धन्यवादः।